Yontaha pravishya mama vacha mimam prasuptam sanjivayatya kila shakti dara swadhamna anyaushchaha stacharana shravana tragadi pranan namo bhagavate purushaya tubhyam purushanaya vasudevaya हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। भगवतः पुराण पुरुषोत्तमस्य परमानुग्रहेण पुराण इतिहास विषये अद्य अस्माकं एकः विषयः वर्तते। यः विषयः अद्य चर्चायाम् अस्ति तथा च विषयचयनस्य महत्कारणं तदस्ति यत् श्रीमद् भागवत महापुराणम् आद्योपान्तं प्रथमस्कन्धात् आरभ्य द्वादशस्कन्धं यावत् सम्पूर्णं श्रीमद् भागवत महापुराणं श्री सोमनाथ संस्कृत विश्वविद्यालय अभ्यासक्रमे शास्त्री प्रथमवर्षात् आचार्य द्वितीयवर्षं यावत् तथा विभाजनं कृतं वर्तते, येन पञ्चवर्षाणाम् अभ्यासकाले पुराणविषयस्य छात्रः समग्रमपि श्रीमद्भागवतमहापुराणम् अध्ययनं कर्तुं शक्नुयात्। प्रतिनिधिरूपेण समेषां पुराणानां प्रतिनिधिरूपेण एकं तादृशम् इदं पुराणं यत् पुराणं कथाक्षेत्रे प्रवचनक्षेत्रे आदर्शरूपं वर्तते, मार्गदर्शकप्रदं वर्तते तथा च छात्रोपकारकं वर्तते। अतः एव विद्यावतां भागवते परीक्षा इति कथ्यते। अतः अद्यतनीयस्य विषयस्य शीर्षकं विद्यावतां भागवते परीक्षा, एतदपि वक्तुं शक्यते। श्रीमद्भागवतमहापुराणस्य विशिष्टः परिचयः एतदपि अवगन्तुं शक्यते। तर्हि विद्याक्षेत्रस्य ज्ञानक्षेत्रस्य न कदापि परिसमाप्तिः भवति। ज्ञानम् अनन्तं वर्तते, किन्तु श्रीमद्भागवतमहापुराणविषये विद्वद्भिः तथा प्रोक्तं वर्तते यत् विद्याभागवतावधिः, ज्ञानस्य परिसमाप्तिः यदि कुत्रचित् भवति चेत् परिणतिः भवति श्रीमद्भागवतमहापुराण। यस्य पुराणरसिकस्य, यस्य पुराणछात्रस्य, यस्य पुराणज्ञस्य, यस्य पौराणिकस्य श्रीमद्भागवते सम्यक् गतिः अस्ति चेत् अयं ग्रन्थः, इदं पुराणं विद्यायाः परिसमाप्तिरूपः ग्रन्थः, परिसमाप्तिरूपं पुराणं कथ्यते। विदुषां विपश्चितां बुधां पण्डितानां विश्रामस्थली विद्यास्थली, अतः यथार्थविदुषां परीक्षा श्रीमद्भागवते भवति इति कृत्वा विद्वद्भिः कथ्यते विद्यावतां भागवते परीक्षा। अयं सम्पूर्णः श्लोकः तथा वर्तते यत् धनञ्जये हाटकसं परीक्षा, महारणे शस्त्रभृतां परीक्षा, विपत्तिकाले गृहिणी परीक्षा, विद्यावतां भागवते परीक्षा। कस्य कुत्र परीक्षा भवति, किन्तु अद्य अस्माकं विषयः वर्तते
विदुषां परीक्षा, ज्ञानिनां परीक्षा, पौराणिकानां परीक्षा श्रीमद् भागवत महापुराणे भवति। अतः प्रश्नः भवति, भागवत महापुराणे तादृशं किम् अस्ति येन सा परीक्षा स्थली इति कथिता? तदग्रे वयं द्रक्ष्यामः भागवतशब्दस्य कोऽर्थः इति प्रश्ने जाते सति भगवतः इदं भागवतम् इति एकः सरलार्थः, इयं व्याख्या, भगवतः इदं भागवतम्। द्वितीय एकः अर्थः तादृशः लभ्यते यत् भगवांश्च भगवन्तश्च भगवन्तश्च एतेषां चरित्रं यस्मिन् तद् भागवतम्। भगवान् अत्र वाङ्मयरूपेण विराजमानः अस्ति, एतदपि श्रीमद्भागवतमहापुराणस्य महात्म्यं, यत् पद्मपुराणे निर्दिष्टं वर्तते, तत्र उक्तं तेनेयं वाङ्मयी मूर्ति प्रत्यक्षा वर्तते हरे। अतः पुराणमिदं भगवतः वाङ्मयस्वरूपं वर्तते इति अस्माभिः अवगन्तव्यम्। भगवन्तश्च भगवन्तश्च इति वारद्वयम् एतदर्थम् उक्तं यत् विद्वांसः कथयन्ति, पुराणरसिकाः पुराणमर्मज्ञः, श्रीमद्भागवतमहापुराणे येषाम् अबाधिता गतिः वर्तते तादृशाः विद्वांसः कथयन्ति यत् भगवन्तश्च भगवन्तश्च इत्यत्र द्विरुक्तिः एतदर्थं क्रियते यत् एकवारं भगवन्तश्च अर्थात् भगवतः अवताराणां वर्णनं, द्वितीयवारं भगवन्तश्च अर्थात् भगवतः ये सन्ति ते भक्ताः, भगवद्भक्ताः, तेषां चरित्रं, तेषां कथाः, तेषां प्रसङ्गाः यत्र भवन्ति तत् श्रीमद्भागवतमहापुराणं। यथा नवमस्कन्दस्य नामधेयं वर्तते ईशानुकथा, यत्र ईश्वरस्य कथा, ईश्वरस्य अनुगमनं ये कुर्वन्ति तादृशाः भक्ताः, तेषामपि कथा, तेषामपि चरित्रं, तेषामपि आख्यानं, व्याख्यानम् इत्येतत् सर्वम् अत्र समये समये, स्कन्धे स्कन्धे, पदे पदे विवरणितं वर्तते। भगवान् अत्र वाङ्मयरूपेण अस्ति, किन्तु भगवतः चतुर्विंशति अवताराणां वर्णनं वारद्वयं वारत्रयम् अत्र श्रीमद्भागवतमहापुराणे आगच्छति। अतः भगवतः अवताराणां वर्णनं, भगवतः लीलानां वर्णनं, भगवद्भक्तानां वर्णनं, एतत् सर्वं यत्र निगूहितं, गुम्फितं, लिखितं, प्रसारितं, प्रतिपादितं वर्तते तत् पुराणं नाम श्रीमद्भागवतमहापुराणम्। अपरः एकः सामान्यः अर्थः अस्ति भगवता प्रोक्तं भागवतं, भगवता यत् कथितम्। अत्र भगवता यत् कथितम् अनेन तत् स्पष्टं भवति यत् भगवता नारायणेन चतुश्लोके भागवतस्य उपदेशः ब्रह्मणे कृतः, अतः भगवता प्रोक्तं। द्वितीयं, श्रीशुकदेवः भगवत्स्वरूपः परीक्षिते कथयति। तृतीयं, श्रीमद्भागवतमहापुराणे एकादशस्कन्धे भगवता श्रीकृष्णेन साक्षात् भागवतोपदेशः परमभक्ताय उद्धवाय प्रदीयते, अतः भगवता प्रोक्तः। अतः साक्षात् वाण्या परमात्मना यत्र यदुक्तं तत्तु भगवता प्रोक्तं, किन्तु अत्र यद्वर्णितं, यद्लिखितं, यत्प्रतिपादितं तत्सर्वं वृत्तमपि मदीयं नास्ति, अपि तु भगवतः वर्तते, भगवता उक्तं वर्तते, अत्र मया किमपि प्रक्षिप्तः भागः न स्थापितः, मदीयं किमपि मन्तव्यमपि अत्र न योजितं, भगवता यत् प्रोक्तं, भगवता यत् कथितं, भगवता यत् सम्मितं तदेव अत्र विवर्णितं वर्तते इति कृत्वा भागवतस्य अपरः एकः सामान्यः अर्थः भवति भगवता प्रोक्तं यत् तत् भागवतम्। भगवतः लक्षणं किम्?
एतदपि अस्माभिः अवगन्तव्यं भवति। भगवान् वदति, किन्तु कः भगवान्, कोऽयं भगवान्, अतः भगवतः लक्षणं किम् इत्यस्मिन् विषये विष्णुपुराणे भगवतः लक्षणद्वयं द्विधा लक्षणं प्रतिपादितं वर्तते। एकम् ऐश्वर्यस्य समग्रस्य धर्मस्य यशसः श्रियः ज्ञानवैराग्ययोश्चैव षण्णां भग इति रणः। एतेषां षण्णां यत्र समवायः भवति, नाम यत्र ऐश्वर्यं धर्मः यशः श्रीः ज्ञानं वैराग्यम् इत्येतेषां समवायः यदि एकस्मिन् कुत्रचिदस्ति चेत् सः भगवान् अस्ति, परमात्मा अस्ति। जीवात्मनि एतत् सर्वं प्रतिक्षणं प्रतिदिवसं प्रकटितरूपेण न भवति, अपि तु भगवति एतत् सर्वं वृत्तम् अयं स्वभावरूपेण अस्ति, कारणम् अयं भगवतः स्वभावः एव इति कृत्वा एते षड्गुणाः यत्र भवन्ति सः भगवान्। श्रीमद्भागवते अपि उक्तं यत् वदन्ति तत् तत्त्वविदः तत्त्वं यज्ज्ञानमद्वयं ब्रह्मेति परमात्मेति भगवान् इति शब्द्यते। एतदपि श्रीमद्भागवतमहापुराणस्य प्रथमस्कन्धे प्रतिपादितम्। यदि वेदान्तिनः सन्ति, उपनिषत्परम्परायां केचन सन्ति, तर्हि तेषां दृष्ट्या तद्ब्रह्म। तथैव दर्शनपरम्परायां, साङ्ख्ययोगपरम्परायां स एव परमात्मा, पुनश्च पुराणपरम्परायाम्, उपपुराणपरम्परायां, रामायणमहाभारते तदेव तत्त्वं, स एव भगवान् इति शब्द्यते, कथ्यते। अपरमेकं लक्षणं विष्णुपुराणे यद्दत्तं तदस्ति उत्पत्तिं च स्थितिं चैव लोकानां गतिं गतिं वेत्ति विद्याम विद्यां च समाच्य भगवान् इति। चतुर्दशभुवनानां चतुराशीतिलक्षपरिमितयोनिस्थजीवानां उत्पत्तिक्रियां, पालनक्रियां, संहारक्रियां यः सम्यक् जानाति, कस्य जीवस्य गतिः, कस्य जीवस्य अगतिः, का विद्या, का अविद्या, एतत् सर्वं सम्यक्तया यः जानाति स वाच्यो भगवान्, स भगवान् इति उच्यते, कथ्यते। जीवात्मनि एतावत् ज्ञानं नास्ति, एतत् सर्वं न जानाति, अपि तु भगवता ब्रह्मणा उत्पत्ति कृता, पुनश्च ब्रह्मणा सृष्टिसर्जनं विहितं, परमात्मना विष्णुना सा एव सृष्टिपालिता, पोषिता, रक्षिता, पुनश्च नारायणेन भगवतः शङ्करावतारेण वा भगवतः शाङ्करीयकार्येण संहारिता सा सृष्टिः। एतत् सर्वं समये समये परमात्मना लीलारूपेण यत् क्रियते, एतद् ज्ञानं यस्मिन् स भगवान् इति अस्माभिः अवगन्तव्यम्। सरलया पद्धत्या विद्वांसः तथापि कथयन्ति यत् कर्तुम् अकर्तुम् अन्यथा कर्तुं समर्थः यः ईश्वरः स भगवान्, यत्किमपि कर्तुं स शक्नोति, अकर्तुमपि शक्नोति, अन्यथा कर्तुमपि शक्नोति, अतः एतत् कार्यं परमात्मा एव जानाति, स एव कर्तुं शक्नुयात्, अन्यस्य जीवस्य तत्र गतिरेव नास्ति, अतः भगवान् भगवान् इति अस्माभिः अवगन्तव्यम्। भागवतस्य लक्षणं किं, भगवतः लक्षणं ज्ञातम्, इदानीम् अस्माभिः भागवते ज्ञेयं यत् भागवतशब्दस्य कोऽर्थः, भागवतस्य लक्षणं किं। तर्हि भातीदं सर्वलोकेषु गीयते नारदादिभिः वरिष्ठं सर्वशास्त्राणां तत्त्वं परमगोपितम्।
परमं तत्त्वमत्र गोपितं निगूहितं वर्तते। एतद् भागवतं भाति, कुत्र भाति? सर्वेषु लोकेषु, भूर्भुवस्वः इति त्रिषु लोकेषु, पुनश्च चतुर्दश लोकेषु अपि श्रीमद्भागवत महापुराणं राजति, भाति, शोभते। किमर्थं? कारणं सर्वेषु लोकेषु भगवत् भक्तस्य देवर्षिनारदस्य अबाधिता गति वर्तते, अतः देवर्षिनारदेन तस्मिन् तस्मिन् लोके एतस्य भागवत महापुराणस्य गानं क्रियते, भागवत महापुराणं गीयते, महिमानं विवर्ण्यते इति कृत्वा एतद् भागवतं पुराणं सर्वेषु लोकेषु भाति, एतद् भागवत महापुराणं सर्वेषु लोकेषु गीयते। किमर्थं भागवत महापुराणमेव गीयते? किमर्थं भागवत महापुराणमेव सर्वेषु लोकेषु भाति? तर्हि वरिष्ठं सर्वशास्त्राणां, सर्वेषु शास्त्रेषु पुराणमिदं महापुराणमिदं वरिष्ठं वर्तते, श्रेष्ठं वर्तते, उत्कृष्टं वर्तते, सर्वोत्तमं वर्तते, ज्ञानपूर्णं वर्तते, वैराग्यपूर्णं वर्तते, भक्तिप्राचुर्यं यत्र वर्तते तादृशमिदं पुराणं। यस्य पुराणस्य कश्चित् चमत्कारः, यस्य पुराणस्य काचिद् अनुभूतिः, देवर्षि नारदेनापि बहु सूक्ष्मतया कृता स्यात्, तेनैव कारणेन देवर्षि नारदेन सर्वेभ्यः पुराणेभ्यः एतदेव पुराणं चितं, यस्य च ज्ञानं कृतम्। पुनश्च प्रश्नः भवति, सर्वेषु शास्त्रेषु किमर्थं वरिष्ठं पुराणमिदं? तर्हि तत्त्वं परमगोपितम्, अत्र परमं तत्त्वं गोपितमस्ति, रहस्यमस्ति, तदत्र निगूहितं वर्तते। तद् रहस्यं किं? तेन रहस्येन पुराणस्यास्य ख्यातिः वर्तते, तेन रहस्येन एव विद्यावतां भागवते परीक्षा इति उच्यते। रहस्यं तादृशमस्ति यत् सर्वैः सहजतया सुलभतया ज्ञातुं न शक्यते, अतः श्रीमद्भागवत महापुराणे परमं तत्त्वं गोपितम् इति अस्माभिः अवगन्तव्यम्। पुनश्च देवी भागवते अपि भागवतस्य लक्षणम् इत्थं दत्तं वर्तते यत् यत्राधिकृत्य गायत्रीं वर्ण्यते धर्मविस्तरः, वृत्रासुरवधोपेतं तद्भागवतमीष्यते। गायत्रीमन्त्रस्य भाष्यभूतं पुराणमिदम्, इदमपि मतं विदुषां वर्तते। यथा वाल्मीकिरामायणे अपि विदुषां तादृशमेव कथनं वर्तते यत् चतुर्विंशतिसहस्रपरिमिताः श्लोकाः यस्मिन् ग्रन्थे सन्ति तादृशः वाल्मीकिरामायणाख्यः ग्रन्थः गायत्रीमन्त्रस्य भाष्यं, तदस्माभिः पूर्वं ज्ञातं। तद्वत् श्रीमद्भागवतमहापुराणे अपि गायत्रीमन्त्रस्य विस्तारः वर्तते। वर्ण्यते धर्मविस्तरः, धर्मस्य विस्तृतं वर्णनं श्रीमद्भागवतमहापुराणे अस्ति इति अनेन पद्येन, अनेन श्लोकेन, अनेन लक्षणेन ज्ञातुं शक्यते। वर्ण्यते धर्मविस्तरः, वृत्रासुरवधोपेत, वृत्रमहाराजस्य वधकथा यस्मिन् पुराणे आगच्छति नाम गायत्रीमन्त्रस्य विस्तारः प्रथमं लक्षणं, धर्मस्य विस्तारः द्वितीयं लक्षणं, वृत्रवधकथा तृतीयं लक्षणम्। एतत्त्रयं यस्मिन् ग्रन्थे भवति वा एतत्त्रयं यस्मिन् ग्रन्थे वर्तते तत् श्रीमद्भागवतमहापुराणम् अस्ति। पञ्चपुराणलक्षणैः समन्वितं दशमहापुराणलक्षणैः मण्डितं श्रीमद्भागवतमहापुराणं वर्तते। पुराणस्य पञ्चलक्षणानि कानि सन्ति इति भवन्तः प्रायः जानन्ति, किन्तु अत्र आवृत्तिरूपेण अस्माभिः यदा यदा इयं वार्ता निर्गच्छति तदा तदा अस्माभिः तस्य स्मरणं कर्तव्यं, स्वाध्यायं कर्तव्यम्।
सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि च वंशानुचरितं चैव पुराणं पञ्चलक्षणम्। एतानि पञ्चलक्षणानि पुराणे भवन्ति, सर्गश्च प्रतिसर्गश्च वंशो मन्वन्तराणि इति। तद्वत् महापुराणस्य दशलक्षणानि भवन्ति, तदपि प्रसिद्धं, किन्तु दशलक्षणमपि द्विधा प्रोक्तं वर्तते। श्रीमद्भागवत महापुराणे एव आगच्छति। द्वितीयस्कन्धे महापुराणस्य दशलक्षणानि प्रतिपादितानि, तद्वत् द्वादशस्कन्धे अपि महापुराणस्य दशलक्षणानि प्रतिपादितानि। अस्माभिः उभयोः ज्ञानं प्राप्यते, द्वितीयस्कन्धस्य द्वादशस्कन्धस्य च। तथा च संक्षेपेण तदपि ज्ञेयं कः भेदः तत्र। तर्हि द्वितीयस्कन्धे महापुराणस्य दशलक्षणानि यानि सन्ति, अत्र सर्गो विसर्गश्च स्थानं पोषणमूतया मन्वन्तरेषानुकथा निरोधो मुक्तिराश्रयः, एतानि दशलक्षणानि श्रीमद्भागवतमहापुराणस्य सन्ति इति विदुषां मतम्। श्रीमद्भागवतमहापुराणं विहाय अन्यानि यानि महापुराणानि सन्ति, तेषु महापुराणेषु कानि दशलक्षणानि भवन्ति, तदर्थं यदुक्तं तद्वादशस्कन्धे उक्तं। यथा सर्गश्च अथ विसर्गश्च वृत्तिरक्षान्तराणि च वंशो वंशानुचरितं संस्थाहेतुरपाश्रयः। अतः उभयोः श्लोकयोः कन्यस्थीकरणं कर्तव्यम्। अत्र दशलक्षणानां पञ्चलक्षणानां च अस्माभिः संक्षेपेण विमर्शः। श्रीमद्भागवत महापुराणं पञ्चलक्षणैः सुशोभितं, दशलक्षणैश्च मण्डितं वर्तते। सप्तदशपुराणानां रचनान्ते खिन्नः व्यासः गुरोः देवर्षिनारदस्य प्रेरणया भक्तिप्रधानं रसमाधुर्यपरिपूर्णं श्रीमद्भागवतं रचयामास। श्रीकृष्णस्य पूर्णा बाल्यलीला अवतारकथा यत्र विवर्णिता वर्तते, तादृशः समाधिभाषारूपः अयं ग्रन्थः वर्तते। सप्तदशपुराणानां रचनान्ते वेदव्यासः खिन्नः अस्ति, अप्रसन्नः अस्ति इति एकम् आश्चर्यं, किन्तु पुराणे अस्माभिः तादृशं प्रमाणं लभ्यते यत् श्रीमद्भागवतमहापुराणस्य रचनायां किं प्रयोजनं, का आवश्यकता, किमर्थं रचितम्, अस्य पुराणस्य आविर्भावः कथं सञ्जातः, एतदर्थमत्र श्रीमद्भागवतमहापुराणे एव देवर्षिनारदः आगच्छति, व्यासनारायणं दृष्ट्वा, खिन्नं व्यासं दृष्ट्वा पृच्छति। तदानीं वेदव्यासः कथयति सप्तदशपुराणानां रचनान्ते अपि मम मनसि एका या प्रसन्नता आवश्यकी, सा प्रसन्नता मया नानुभूयते। तदानीं देवर्षिनारदेन यदुच्यते, तेन कारणेन श्रीमद्भागवतमहापुराणस्य जन्म जातम्। भवद्भिः एतावत्कालपर्यन्तं यानि पुराणानि रचितानि तानि पुराणानि ज्ञानपूर्णानि आसन्, तत्र सृष्टिवर्णनं, अवताराणां कथा, सृष्टिप्रक्रियायाः वर्णनं, चतुराशीतिलक्षपरिमितयोनिनां वर्णनम् उल्लेखः वा, वैद्यकसंहिता, आयुर्वेदः, धनुर्वेदः, गान्धर्ववेदः, शिल्पस्थापत्यकलादिवेदानां वर्णनं भवद्भिः तेषु पुराणेषु कृतं, किन्तु एतावत्कालपर्यन्तं भक्तिपूर्णं, भक्तिभरितं साहित्यं न किमपि रचितम् इति कृत्वा तद्ज्ञानं शुष्कमिव प्रतीयते। भक्त्या क्लेदितं ज्ञानं पुष्टं भवति, मोदकरं भवति, प्रमोदकरं भवति, आनन्ददायकं भवति। अतः आनन्दमूर्तेः भगवतः श्रीकृष्णचन्द्रस्य बाल्यादिलीलानां वर्णनं भक्तिप्राधान्येन, भक्तिप्राचुर्येण यदि भविष्यति चेत् चेतसि आनन्दः स्वयमेव
प्रकाशितः भविष्यति। एतादृशी प्रेरणा यदा देवर्षि नारदेन श्रीव्यासमहर्षये प्रदत्ता तदानीं वेदव्यासेन समाधि अवस्थायां तपः तप्त्वा श्रीमद्भागवत महापुराणस्य रचनायै स्वं मनः प्रवृत्तः। श्रीमद्भागवत महापुराणं तादृशं पुराणं यस्य महापुराणस्य भाषा अन्येभ्यः पुराणेभ्यः काचित् विलक्षणा प्रतीयते, एतदपि विदुषां कथनमस्ति। अन्येषां पुराणानाम् अध्ययनं कुर्वन्तु, अन्येषां पुराणानां भाषां पश्यन्तु, उभयत्र संस्कृतमेव अस्ति। संस्कृतगिरया, संस्कृतभाषया, सुरगिरया एव पुराणानि वेदव्यासेन रचितानि सन्ति, किन्तु तथापि श्रीमद्भागवतमहापुराणस्य यद् वैशिष्ट्यमस्ति, यद् वैलक्षण्यमस्ति, तत् तस्य पुराणस्य भाषया एव प्रतीयते। भावप्राचुर्यं, भावपूर्णत्वं, भक्तिभरितं तु अस्ति एव, किन्तु एतस्य पुराणस्य महत्त्वमेव तादृशमस्ति, तद् महत्त्वं तस्य पुराणस्य गुरुशिष्यपरम्परया अध्ययनेन एव ज्ञातुं शक्यते। यथा अन्येषां पुराणानां वेदव्यासपुत्रेण श्रीशुकदेवेन अध्ययनं कृतं न वा इति न जाने, न कुत्रापि प्रमाणं लभ्यते, अपि तु श्रीमद्भागवतमहापुराणविषये भागवतमहापुराणे एव द्वितीयस्कन्धे श्रीशुकदेवः कथयति यत् द्वापरयुगे पितुर्द्वैपायनादहम् अधीतवान् द्वापरादौ पितुर्द्वैपायनादहम्। अहं गुरुशिष्यपरम्परया साक्षात् उपविश्य अहं भागवतं पठितवान्, पुनश्च अहं श्रावितवान्। अतः भागवतस्य अध्ययनं प्रतिश्लोकं प्रतिपदम् आवश्यकं चेदेव ज्ञातुं शक्यते। अतः गुरोः कृपां विना, गुरोः अध्यापनं विना श्रीमद्भागवतमहापुराणम् आद्योपान्तं सम्यक्तया ज्ञातुं न शक्यते। एतादृशमिदं पुराणं वर्तते इति कृत्वा तस्य प्रधानं कारणमस्ति अत्र वेदव्यासस्य समाधिभाषा वर्तते इति कृत्वा अस्माभिः एतस्य पुराणस्य अध्ययनं शास्त्रीप्रथमवर्षादारभ्य आचार्यद्वितीयवर्षं यावत् अभ्यासक्रमे स्थापितम्, अध्यापनं च क्रियते। अध्यात्मजगति त्रीणि प्रमाणानि आसन्, वेदाः प्रमाणभूताः ग्रन्थाः, ब्रह्मसूत्राणि प्रमाणानि सन्ति, तथा च श्रीमद्भगवद्गीता अपि अध्यात्मजगति एकं प्रमाणं, किन्तु चतुर्थप्रमाणरूपेण जगद्गुरुश्रीमद्वल्लभाचार्येण स्वटीकायाम् एतत् कथ्यते यत् वेदाः श्रीकृष्णवाक्यानि ब्रह्मसूत्राणि चैव हि समाधिभाषाव्यासस्य प्रमाणं तच्चतुष्टये, तत्त्वार्थदीपनिबन्धः इत्याख्यः ग्रन्थः वर्तते। एतस्मिन् ग्रन्थे जगद्गुरुश्रीमद्वल्लभाचार्येण त्रीणि प्रमाणानि आसन्, किन्तु चतुर्थं प्रमाणं श्रीमद्भागवतं वर्तते, किन्तु अत्र भागवताय किं विशेषणं दत्तं चेत् कथितं समाधिभाषाव्यासस्य, एतदवगन्तव्यमस्ति। समाधिभाषाव्यासस्य नाम श्रीमद्भागवतमहापुराणं, यथा महाभारतस्य अपरम् एकं नाम वर्तते शतसहस्रसंहिता, तथैव श्रीमद्भागवतमहापुराणस्य अपरं नाम किं चेत् तत्र विविधानि नामानि सन्ति, यथा परीक्षितशुकसंवादः, यथा समाधिभाषा एवं। भागवते द्वादशस्कन्धाः सन्ति,
35-300 अध्यायाः सन्ति, 18,000 परिमिताः श्लोकाः सन्ति। परीक्षित सुखदेव संवादः अस्मिन् ग्रन्थे वर्तते। पुराण परंपरायां पुराण शिरोमणि रूपेण अयं ग्रन्थः राराजते। अतएव अस्माभिः अयं ग्रन्थः व्यासक्रमे स्थापितः। अस्य ग्रन्थस्य विशेषतया अध्ययनं क्रियते, अध्यापनं क्रियते। अतएव एतस्य महापुराणविशेषस्य समाजे बहुधा कथाः भवन्ति। भागवते किं न विद्यते, अर्थात् भागवते सर्वमस्ति इति कृत्वा विपश्चितां परीक्षणाय आधारभूतं ज्ञान कर्म भक्ति प्राचुर्यं यस्मिन् महापुराणे आगच्छति तादृशं महापुराणमिदं श्रीमद्भागवतमहापुराणमस्ति। 67-5 लक्ष परिमितानि अक्षराणि यत्र विलसन्ति। महाप्रभोः जगद्गुरोः श्रीमद्वल्लभाचार्यस्य मतानुसारं श्रीमद्भागवतमहापुराणस्य 70 अर्थप्रतिपादनं भवति। बहु महत्वपूर्णः अयं बिन्दुः, भवद्भिः एतत् अवगन्तव्यम्। श्रीमद्भागवतमहापुराणस्य अपरमपि एकं नाम इदानीं स्मरणे आगतं, यद् पारमहंसिसंहिता। परमहंसानाम् एव यत्र अबाधिता गतिः अस्ति तादृशं महापुराणमिदं। किन्तु अत्र शब्दः एकः अस्ति, संहिता, परमहंससंहिता, पारमहंस्यां संहितायाम् इति यदा कस्यचित् एकस्य स्कन्धस्य परिसमाप्तिः भवति तदानीं पुष्पिकायाम् आगच्छति। अतः संहिता इत्यस्य शब्दस्य अर्थः महापुरुषैः तथा क्रियते यत् तत्र पूज्यः विश्ववन्द्यश्रीकृष्णशङ्करशास्त्रिणः पूज्य दादाजीचरणः तथा कथयन्ति स्म संहिता इत्यस्य शब्दस्य अर्थविषये, यत् यस्य ग्रन्थस्य एकमपि अक्षरं वृथात्वं न भजते, सप्रयोजनं सकारणं तस्य स्थापना अस्ति, तस्य प्रतिपादनम् अस्ति, तस्य उल्लेखः अस्ति, तस्य प्रयोगः अस्ति। अतः वा इव हि ह च एवम् इत्यादयः अव्ययाः अपि विना प्रयोजनं न प्रयुक्ताः। तादृशः यः ग्रन्थः भवति तस्मै ग्रन्थाय एव संहिता इति कथ्यते। अतः श्रीमद्वल्लभाचार्येण उक्तं यत् श्रीमद्भागवतमहापुराणस्य श्लोकानां 70 अर्थप्रतिपादनं कर्तुं शक्यते। शास्त्रे, ध्याये, प्रकरणे, श्लोके, वाक्ये, पदेक्षरे एकार्थं 70 जानन् न विरोधेन मुच्यते। 7 प्रकारेण अर्थज्ञानं यः करोति स एव अविरोधेन विना विरोधं तस्य मुक्तिः भवति इति अत्र कथनस्य आशयः वर्तते। श्रीमद्भागवतम् एकं शास्त्रं, श्रीमद्भागवते बहूनि प्रकरणानि सन्ति, अतः प्रकरणग्रन्थोऽपि वर्तते। शास्त्रे, ध्याये, अत्र अस्माभिः आदौ उक्तं 35-300 अध्यायाः यत्र सन्ति। अतः शास्त्रे, ध्याये, प्रकरणे, श्लोके गुरवः तथा कथयन्ति यत् एकस्य श्लोकस्य न्यूनातिन्यूनतया अर्थद्वयं भवति। एकस्तु अर्थः तत्र ग्रन्थे प्रतिपादितः एव भवति भाषान्तररूपेण, किन्तु अपरोपि एकः अर्थः न्यूनातिन्यूनम् अर्थद्वयं भवत्येव। अधिकाधिकं कस्यचित् श्लोकस्य अर्थः करणीयः चेत् गुरुकृपया, गुरुसेवया, टीकाग्रन्थानाम् अध्ययनेन, महापुरुषाणां
ఆశ్రయణ అధికాధికం శ్రవణేన అధికాధికం చింతనేన ఏవ శక్యతే. అతః యథా ఆద్యపద్య శతకం ఇతి ఏకః గ్రంథః ప్రకాశితః పూజ్యైః దాదాజీ చరణైః యత్ర శ్రీమద్ భాగవత మహాపురాణస్య ప్రథమ స్కంధస్య ప్రథమాధ్యాయస్య ప్రథమ శ్లోక జన్మాద్యస్య యతోన్వయాత్ తరత తస్య ఏకస్య శ్లోకస్య శతదార్థ ప్రకాశనం కృతం. నామ ఏకస్య శ్లోకస్య శతం అర్థాః కృతాః. కీదృశీ అస్మాకం సంస్కృతి, కీదృశ అస్మాకం జ్ఞానవైభవః, కీదృశీ అస్మాకం పరంపరా, కీదృశం భావగాంభీర్యం అర్థగాంభీర్యం, కీదృశం విదూషాం పాండిత్యం, ఏతత్ సర్వం అనేన ఏవ జ్ఞాయతే యద్ ఏకస్య శ్లోకస్య శతాధికః అర్థాః అపి కర్తుం శక్యంతే. అతః అస్మాభిః ఏతద్ అవగంతవ్యం యద్ యస్య శ్లోకస్య అర్థజ్ఞానమస్తి తద్ అర్థజ్ఞానం తు అస్మాభిః గ్రంథాత్ అధీతం పఠితం జ్ఞాతం. కింతు చింతనాంతే మననాంతే అస్మాభిరపి అపరః కశ్చిద్ ఏకః సాన్వయ అర్థః క్రియతే చేద్ ఏవ న్యూనాతి న్యూన తయా ద్విధా యద్ అర్థజ్ఞానం భవతి తద్ అస్మాభిః క్రియతే. అదా అధికాధిక అర్థజ్ఞానాయ మహాపురుషాణం గురుణాం ఆశ్రయ కరణీయ సేవా కరణీయ తేన చ కాలాంతరే యదా విద్యా పరిపక్వా భవతి సేవా పరిపక్వా భవతి జ్ఞానం పరిపక్వం భవతి తదానీ అన్యషాం అర్థానామపి బోధః స్వతః ఏవ జాయతే. కింటు భగవత్ కృపాం వినా ఏతద్ అశక్యం. సమగ్రేపి పురాణ వాంగ్మయే న తథా మాధుర్యం. సమగ్రేపి పురాణ వాంగ్మయే అన్యషాం పురాణాం న తథా మాధుర్యం ప్రతీయతే యాదృశం మాధుర్యం శ్రీమద్ భాగవత్ మహాపురాణస్య ప్రతీయతే. ఇదం పురాణం చేత ప్రసాద జననం వివేకాలోక ప్రసారకం అస్తి. అతఏవ మహాత్మ్యేవ ఉక్తం వివేకో వర్ధతే కథం. వివేకస్యోదయః భవతి చేదేవ అస్మాభిః అన్యషాం గ్రంథానాం అధికార ప్రాప్తిః కర్తుం శక్యతే. అధికార ప్రాప్తి పశ్చాత్ భవిష్యత్. అత్రైవ వ్యాస ఉవాచ తథా ఉక్తం యత్ శృణురాజన్ ప్రవక్ష్యామి పురాణం గుహ్యమద్భుతం పుణ్యం భాగవతం నామ నానాఖ్యానయుతం శుభం. నానాఖ్యానాని యస్మిన్ పురాణే సంతి తాదృశం శ్రీమద్ భాగవత మహాపురాణం వర్తతే ఇతి కృత్వా అత్ర ఉక్తం శృణు రాజన్. ఏ రాజన్ తం శృణు. తద్వత్ సర్వేషు పురాణేషు ఛందసాం వైవిధ్యం అస్తి తతోప్యధికం ఛందసాం వైవిధ్యం శ్రీమద్ భాగవత మహాపురాణే లభ్యతే. నామ శ్రీమద్ భాగవత మహాపురాణే యావంతి ఛందాంసి ప్రయుక్తాని సంతి న తథా అన్యత్ర ప్రతీయతే. గద్యపద్యం ఉభయమపి అన్యేభ్యః పురాణేభ్యః విలక్షణం ప్రతీయతే. సురగిరాయామేవ సంస్కృతేనేవ సమగ్రమపి పురాణవాంగ్మయం వర్తతే కింతు శ్రీమద్ భాగవత మహాపురాణం విలక్షణం వర్తతే. తత్ స్థలే స్థలే ప్రతీయతే. భాగవతస్య స్వరూపం అన్యేభ్యః పురాణేభ్యః ప్రతితతమం వర్తతే. ఏతద్ భాగవతం నామ పరమం జ్యోతిః సత్యం పరం ధీమహి ఇతి వాక్యేన అస్య పురాణస్య ప్రారంభ భవతి. పునశ్చ ద్వాదశ స్కందే త్రయోదశ అధ్యాయే సత్యం పరం ధీమహి అనేనేవ వాక్యేన అస్య మహాపురాణస్య పరిసమాప్తిరపి భవతి. తథా చ యథా గద్యం కవీనా నికషం వదంతి ఇతి కథ్యతే తథైవ భాగవతం విదూషాం నికషం వదంతి. గద్యేన విదూషాం పరీక్షా భవతి,
तथैव भागवतेनापि विदुषां परीक्षा भवति। अतः इत्थमपि वक्तुं शक्यते यत् भागवतं विदुषां निकषं वदति। स्वल्पेन कालेन श्रीमद्भागवत महापुराणस्य वैशिष्ट्यं प्रतिपादयितुं महापुरुषाणामपि सामर्थ्यं नास्ति चेत् अहं तु अल्पज्ञः। अधिकं किं वक्तुं शक्नुयां, किन्तु निगमकल्पतरुर्गलितं फलं धर्मप्रोषितकैतवोत्र परमो एवं श्रीमद्भागवतं पुराणतिलकम् इति त्रिभिः श्लोकैः अपि वारद्वयं श्रीमद्भागवतमहापुराणे भागवतस्य महिमा विवर्णितः वर्तते। पद्मपुराणोक्तभागवतमाहात्म्ये अपि इमे त्रयः श्लोकाः सन्ति। श्रीमद्भागवतमहापुराणस्य प्रथमे स्कन्धे प्रथमे अध्याये त्रिषु श्लोकेषु द्वौ श्लोकौ स्तः, तृतीयश्च श्लोकः श्रीमद्भागवतं पुराणममलम् इत्याख्यः श्लोकः तृतीयः द्वादशस्कन्धे त्रयोदशाध्याये वर्तते। नाम समेषां पुराणानां तिलकभूतं पुराणमिदम् इति कृत्वा उक्तं श्रीमद्भागवतं पुराणतिलकमिति। श्रीमद्भागवतमहापुराणे काश्चन पञ्चाध्याय्यः सन्ति यत्र विदुषाम् अधिकतया परीक्षा भवति। अतः उक्तं विद्यावतां भागवते परीक्षा। विद्यावतां भागवते परीक्षा इति वक्तुं बहूनि कारणानि सन्ति, किन्तु तेषु प्रमुखप्रमुखकारणानाम् अस्माभिः इदानीं संक्षेपेण चर्चा विधीयते। तृतीयस्कन्धे कपिलपञ्चाध्यायी वर्तते, चतुर्थस्कन्धे ध्रुवपञ्चाध्यायी वर्तते, तस्मिन्नेव चतुर्थे स्कन्धे पुरञ्जनपञ्चाध्यायी वर्तते, पञ्चमस्कन्धे खगोलभूगोलपञ्चाध्यायी आगच्छति, सप्तमे स्कन्धे धर्मपञ्चाध्यायी वर्तते, दशमस्कन्धे प्रसिद्धा रासपञ्चाध्यायी वर्तते, तथा च एकादशे स्कन्धे ज्ञानपञ्चाध्यायी वर्तते। रासपञ्चाध्यायी सुप्रसिद्धा वर्तते, किन्तु रासपञ्चाध्याय्याम् अपि समेषां श्रोतॄणां सहजतया गतिः न भवति, कारणं तत्र संशयः भवति परीक्षितः मनसि अपि भगवद्विषयकः प्रश्नः। अतः तस्मिन्नवसरे श्रीशुकदेवः कथयति यत् हरिः हरिः अस्ति, श्रीकृष्णः कृष्णः अस्ति, तेजीयसां न दोषाय वन्यसर्वभुजो यथा इति तत्र उक्त्वा संक्षेपेणैव समाधानं ददाति श्रीशुकदेवः। किन्तु भगवतः महिमा प्रतिपादकः अयं ग्रन्थः भागवतः वा इदं भागवतं महापुराणं यत्र एतेषाम् अध्यायानां सहजतया अर्थबोधः न भवति। चतुश्लोकी भागवतं यत्र गूढोपदेशः वर्तते, वृत्रचतुश्लोकी यत्र भक्तिप्राचुर्यं वर्तते, असुरोऽपि असुरयोन्यामपि वृत्रमहाराजेन यादृशी स्तुतिः क्रियते, विद्वद्भिः प्रशंसा क्रियते वृत्रमहाराजस्य। अजातपक्षा इव मातरं खगा स्तम्यं यथा वत्सतरा क्षुधार्ता प्रियं प्रियेव पृषितं विषण्णा मनोरविन्दाक्ष दिदृक्षते त्वं, कीदृशी दिदृक्षा अस्ति भगवन्तं द्रष्टुम् इच्छा दिदृक्षा। ममोत्तमश्लोकजनेषु सख्यम् इत्यादिकं बहु रसपूर्णं वर्तते। भीष्मस्तुतिः श्लाघ्यास्तुतिः, एकः प्रसिद्धः ग्रन्थः वर्तते श्रीमद्भागवतमहापुराणोक्तस्तुतीनां सङ्ग्रहः, स्तुतिसङ्ग्रहः। तर्हि अस्मिन् विषये अधिकं किं वक्तुं शक्नुयां, किन्तु चतुश्लोकी भागवतं पुरञ्जनोपाख्यानं पञ्चमस्कन्दः मन्वन्तरानुसारं कालगणना, नवमस्कन्धे वंशानां विस्तृतं गभीरं वर्णनं, सनामवर्णनं, रासपञ्चाध्यायी, वेदस्तुति, एकादशस्कन्धः, एतत् सर्वं प्रमुखतया यत्र अतिगूढत्वं वर्तते, यत्र अत्यावश्यकरूपेण गुरोः सकाशादेव ज्ञातुम् अवगन्तुं प्रयासः करणीयः भवति, विना गुरुं संसारसागरं तर्तुं न शक्यते। तद्वत् श्रीमद्भागवतमहापुराणाख्यं समुद्रमपि
परितुम गुरोः सान्निध्यं परमावश्यकं एतादृशं श्रीमद्भागवत महापुराणं वर्तते। अनेन भागवतं तादृशं सरोवरं प्रतीयते यत्र परमहंसानामेव विहरणं विचरणं श्लोककुसुमस्थं रसं पुण्यश्लोकस्य परमं सुखं च अनुभूयते। परमहंसाः ये सन्ति प्रपेदिरे प्राक्तनजन्मविद्या तद्वत् बहूनां जन्मनां पुण्यं संचितं वर्तते गुरोः महती कृपा वर्तते चेदेव श्रीमद्भागवत महापुराणस्य सरोवरस्य रसमाधुर्यम् आस्वादयितुं सामर्थ्यं भवति। वेणुगीतं भ्रमरगीतं युगलगीतं तथा प्रकृतिवर्णनं सरुदयानां चेतः भरति तादृशं सर्वं वृत्तमत्र श्रीमद्भागवत महापुराणे तत्र भवता वेदव्यासेन समाधिभाषया प्रतिपादितं वर्तते। भगवत कृपया गुरोः अनुग्रहेण भवतां पुरस्तात् श्रीमद्भागवत महापुराणस्य महिमानं विषये वैशिष्ट्यं प्रतिपादयितुं या प्रेरणा परमात्मना कृता या महती कृपा गुरुणा विहिता तया कृपया तया प्रेरणया एव एतत् प्रतिपादितम्। अधिकं समये समये अस्माभिः टीकाग्रन्थानाम् आश्रयं कृत्वा अस्मिन् विषये एव अधिकं विनीयं भवति एतावदेव नास्ति किन्तु एतदपि अस्ति। अतः गरुडस्य उड्डयनं स्वगत्या भवति मक्षिकाणाम् उड्डयनं स्वगत्या भवति एतदपि श्रीमद्भागवत महापुराणे प्रथमस्कन्धे आगच्छति। अतः अस्माभिः मक्षिकागत्या इदानीं श्रीमद्भागवत महापुराणस्य किञ्चित् वैशिष्ट्यं ज्ञातम् एतदस्ति अस्माकं परमं सौभाग्यम्। अत्रावसरे पुनरेकवारं भवतां सर्वेषां श्रोतॄणां छात्राणां पुराणरसिकानां हृदिस्थितं परमात्मानं मत्वा धन्यताम् अनुभूय एतावद्वचसा अहं विरमामि। नमो नमः, धन्यवादः, जयतु संस्कृतं, जयतु भारतं, जयतु सोमनाथः।